ॐ भूतप्रेतपिशाचाद्यां यस्य स्मरणमात्रतः दूरदेव पलायन्ते दत्तात्रेयं नमामि त्वम्। ॐ भूतप्रेतपिशाचाद्यां यस्य स्मरणमात्रतः दूरदेव पलायन्ते दत्तात्रेयं नमामि त्वम्। ॐ भूतप्रेतपिशाचाद्यां यस्य स्मरणमात्रतः दूरदेव पलायन्ते दत्तात्रेयं नमामि त्वम्। ॐ भूतप्रेतपिशाचाद्यां यस्य स्मरणमात्रतः दूरदेव पलायन्ते दत्तात्रेयं नमामि त्वम्। ॐ भूतप्रेतपिशाचाद्यां यस्य स्मरणमात्रतः दूरदेव पलायन्ते दत्तात्रेयं नमामि त्वम्। ॐ भूतप्रेतपिशाचाद्यां यस्य स्मरणमात्रतः दूरदेव पलायन्ते दत्तात्रेयं नमामि त्वम्। ॐ भूतप्रेतपिशाचाद्यां यस्य स्मरणमात्रतः दूरदेव पलायन्ते दत्तात्रेयं नमामि त्वम्। ॐ भूतप्रेतपिशाचाद्यां यस्य स्मरणमात्रतः दूरदेव पलायन्ते दत्तात्रेयं नमामि त्वम्। ॐ भूतप्रेतपिशाचाद्यां यस्य स्मरणमात्रतः दूरदेव पलायन्ते दत्तात्रेयं नमामि त्वम्। ॐ भूतप्रेतपिशाचाद्यां यस्य स्मरणमात्रतः दूरदेव पलायन्ते दत्तात्रेयं नमामि त्वम्। ॐ भूतप्रेतपिशाचाद्यां यस्य स्मरणमात्रतः दूरदेव पलायन्ते दत्तात्रेयं नमामि त्वम्। ॐ भूतप्रेतपिशाचाद्यां यस्य स्मरणमात्रतः दूरदेव पलायन्ते दत्तात्रेयं नमामि त्वम्। ॐ भूतप्रेतपिशाचाद्यां यस्य स्मरणमात्रतः दूरदेव पलायन्ते दत्तात्रेयं नमामि त्वम्। ॐ भूतप्रेतपिशाचाद्यां यस्य स्मरणमात्रतः दूरदेव पलायन्ते दत्तात्रेयं नमामि त्वम्। ॐ भूतप्रेतपिशाचाद्यां यस्य स्मरणमात्रतः दूरदेव पलायन्ते दत्तात्रेयं नमामि त्वम्। ॐ भूतप्रेतपिशाचाद्यां यस्य स्मरणमात्रतः दूरदेव पलायन्ते दत्तात्रेयं नमामि त्वम्। ॐ भूतप्रेतपिशाचाद्यां यस्य स्मरणमात्रतः दूरदेव पलायन्ते दत्तात्रेयं नमामि त्वम्। ॐ भूतप्रेतपिशाचाद्यां यस्य स्मरणमात्रतः दूरदेव पलायन्ते दत्तात्रेयं नमामि त्वम्।
ॐ भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रतः दूरदेव पलायन्ते दत्तात्रेयं नमामि तम्। ॐ भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रतः दूरदेव पलायन्ते दत्तात्रेयं नमामि तम्। ॐ भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रतः दूरदेव पलायन्ते दत्तात्रेयं नमामि तम्। ॐ भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रतः दूरदेव पलायन्ते दत्तात्रेयं नमामि तम्। ॐ भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रतः दूरदेव पलायन्ते दत्तात्रेयं नमामि तम्। ॐ भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रतः दूरदेव पलायन्ते दत्तात्रेयं नमामि तम्। ॐ भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रतः दूरदेव पलायन्ते दत्तात्रेयं नमामि तम्। ॐ भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रतः दूरदेव पलायन्ते दत्तात्रेयं नमामि त्वम्। ॐ भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रतः दूरदेव पलायन्ते दत्तात्रेयं नमामि त्वम्। ॐ भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रतः दूरदेव पलायन्ते दत्तात्रेयं नमामि त्वम्। ॐ भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रतः दूरदेव पलायन्ते दत्तात्रेयं नमामि त्वम्। ॐ भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रतः दूरदेव पलायन्ते दत्तात्रेयं नमामि त्वम्। ॐ भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रतः दूरदेव पलायन्ते दत्तात्रेयं नमामि त्वम्। ॐ भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रतः दूरदेव पलायन्ते दत्तात्रेयं नमामि त्वम्। ॐ भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रतः दूरदेव पलायन्ते दत्तात्रेयं नमामि त्वम्। ॐ भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रतः दूरदेव पलायन्ते दत्तात्रेयं नमामि त्वम्। ॐ भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रतः दूरदेव पलायन्ते दत्तात्रेयं नमामि त्वम्। ॐ भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रतः दूरदेव पलायन्ते दत्तात्रेयं नमामि त्वम्। ॐ भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रतः
दूरदेव पलायन्ते दत्तात्रेयं नमामि तम्